सद्गुरुनाथ महाराज की जय। ममाग्नेवर्चो विहवेश्वस्तु वजन्द्वयन्धानास्तनुवं वशेमा मह्यन्नमन्दां प्रतिशतसहस्रस्वराध्यक्षेन प्रतनाजरेम। मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः। मम अन्तरिक्ष मरुकोपमस्तु मह्यं वातः पवदाङ्गामे अस्मिन्। देवा द्रविणमायरन्धां मय्याशिरस्तु मयि देवहूतिः। देव्या होदारा वरुढन्त पूर्वेरिष्टा स्याम तनुवा सुवीराः। मह्यं यजन्त मम यानि हव्यागोतिः सत्या मनसो मे अस्तु। ये नो मानिका अङ्गतमच्चनाहं विश्वे देवासो अधिवोटदामे। देवे एशरुर्वेरुणक्रुणोत विश्वे देवास इह वीरयध्वो। महास्महे पजरामादनो भिर्मार्धामत्विडदे सोमराजन्। अद्भिर्मन्युं प्रतिनुदं पुरस्तारदब्धो गोपाः परिवाहिनस्तो। प्रत्यञ्जो यन्तु नगुरः पुनस्ते मेढान् रित्तं प्रबुधा विनेरदो। धाता धातॄणां भुवनस्य यस्पतिर्देवगौ सवितार्वभिमातिराहो। युमे यत्नमश्विनो भा बृहस्पतिर्देवाः पा आदित्या उपरि स्पृढं मोग्रञ्जे तारमधिरारमकृन्न। सर्वाञ्चमिन्द्र ममुतो हवामहे योगो जिद्धन हृदश्वजिद्यः। यमन्नो रत्यं विहवेरुद स्वास्य कुल्मो हरिवो मेदिनं त्वा। देवें वाचम जनयन्त देवास्तां विश्वरूपाः पशवो वदन्ते। हानो मन्द्रे रमोर्जन् दुहानाथे अनुर्वागस्मानुपदुष्टदेदु। अयं मुहूर्तस्य मुहूर्तो अस्तु। एतत्सु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। तदेव लग्नं सुदिनं तदेव तारा बलं चंद्र बलं तदेव विद्या बलं देव बलं तदेव लक्ष्मी पदे ग्रीवं स्मरामि। योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विदयो भूधर्ध्वानि धर्मधर्मम। सकल कल्याण भाजनं यत्र जायते पूर्णसमयं नित्यं भजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति देशाममङ्गलम्। भगवान् मङ्गलार्थनो हरिः। आपदामपहर्तारं दातारं सर्वसम्पदा मङ्गलाभिरामो श्रीरामं भूयो भूयो नमाम्यहम्। शोकः एकदन्तश्च कपिलौ गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः। भूमकेतुर्गणाध्यक्षोपालचन्द्रो गजाननः। मकरन्दशोर्पकर्णो हेरम्बस्कन्दपूर्वजः। षोडशैतानि नामानि यप्पटे शृणुयाद विद्यारम्भे विवाहेण प्रवेशे निर्गमे तथा ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नापदान्तरे। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरिण नारायण नमोऽस्तु ते। लक्ष्मी नारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। हिरण्यगर्भाभ्यां नमः। पुरन्दराभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। सीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो गोब्राह्मणेभ्यो नमो नमः। मातृदेवो भव पितृदेवो भव आचार्य देवो भव आचार्यदेवो भव देवता ग्राम देवता कुल देवता सर्व देवता समस्त देवता
सद्गुरवे नमः सुमुहूर्तकाले सूर्यादीनां ग्रहाणाम् अत्यन्तानुकूलता बलसिद्धिरस्तु प्रक्षाल्य आचम्य आचम्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः विक्रमाय नमः रामनाय नमः श्रीधराय नमः श्रीकेताय नमः रामाय नमः रामोदराय नमः हरिहराय नमः वासुदेवाय नमः नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षराय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हराय नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तो भूतविदाजा एते भूमिपारगा एते रामविरोधेन ब्रह्मकर्मसमारभे पन्तु ये भूता भूमि संस्थिता ये भूता विघ्नकर्ता रस्ते गच्छन् दुर्विपाद्यया पृथिव्याहमेरो पृष्ठर्षिः कूर्मो देवता चन्दः आसने विनियोगः सनाय नमः प्रणवस्य परब्रह्मरुधिः परमात्मा देवता वैवी गायत्री छन्दः यामि जपे विनियोगः अङ्गुल्या ग्रेनासिकाग्रे सम्पेड्यं पापनाशन प्राणायामिदं प्रोक्तं हृदि परिकल्पितम् यो देवः सविता अस्माकन्ध्यो धर्मादगोदरेत् प्रेरयेतस्य भर्गस्तद्वरेण्यपवास्महे आपो ज्योतिरसोऽमृतं ब्रह्मवोर्भवस्वरो शुभे शोभने मंगले मुहूर्ते पृथिव्याम्बोद्वीपे भरतवर्षे भरतखण्डे दक्षिण दिग्भागे शैलस्य वायव्य प्रदेशे कृष्णावेण्यान् गोदावरयोर्मध्यदेशे समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधो अस्मिन् वर्तमान व्यवहार केडान्द्रमानेन प्रभाडजस्त संवत्सराणां मध्ये वर्तमाने श्री प्लवनाम संवत्सरे दक्षिणायने वृषर्दो श्रावण मासे कृष्ण पक्षे सप्तम्यां तिथो वासरः वासरस्तु वासरे शुभवासरे शुभ नक्षत्रे शुभ योगे शुभकरणये वंगुन विशेषण विशिष्टायां शुभ तिथौ सर्वे भक्तजनानां गोत्रोद्भवस्य నామధేయస్య అందరు గోత్రము పేర్లు చెప్పుకోండి. శ్రావణ మాసము మాసాంతం రోజులు ఎంతో అట్టహాసంగా జరుపుకున్నాం. ఈరోజు రోజు చూసి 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 అలంకరణ అద్భుతంగా చూసి ఈరోజు చిన్నగా ఉండేసరికి మీకు తెలుసు కదా, నిన్నటి రోజు వైభవోత్సవంలో తెల్లవారుజామున 4 ఇంటికి వచ్చేసరికి మరి మిగతా కార్యక్రమము ఆపకూడదు కాబట్టి వచ్చి కార్యక్రమం చేస్తున్నాను. మళ్ళీ రేపటి రోజు ఆ సుందరమూర్తుల అలంకరణలు శోభాయమానము ఖచ్చితంగా మళ్ళీ తిలకిస్తాము. గోత్రము చెప్పుకునేటువంటి సమయం ఆసన్నమైంది. గోత్రము పేర్లు స్మరించుకోండి, సంకల్పము వినండి చాలు. గోత్రోద్భవస్య నామధేయస్య అస్మాకం సహకుటుంబానాం సభాంతవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామ్య మోక్ష చతుర్విధ బల పురుషార్థ సిద్ధ్యర్థం ధనకనక వస్తు వాహన వృద్ధ్యర్థం ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం మనోవాంఛా మనస్సంకల్పిత మనోభీష్టా ఫలసిద్ధ్యర్థం శ్రీగురు పరమగురు పరమేష్టి గురు పరాత్పర గురు శ్రీ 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 అజిలావజుల వెంకటరమణయ్య గణపతి సచ్చిదానంద గురు దత్తాత్రేయ స్వామి సంపూర్ణ అనుగ్రహతా సిద్ధ్యర్థం మనోవాంఛా మనస్సంకల్పిత మనోభీష్టా ఫలసిద్ధ్యర్థం మేధా దక్షిణామూర్తి సరస్వతీదేవి హయగ్రీవదేవత అనుగ్రహతా సిద్ధ్యర్థం జాతకరీత్యా జన్మలగ్నవశాదు జన్మరాశివశాదు జన్మాంశవశాదు నామనక్షత్రవశాదు నామరాశివశాదు నామాంశవశాదు ఉచ్చవశాదు నీచవశాదు స్వరాక్షరవశాదు అంగగ్రహవశాదు భావగ్రహవశాదు దినగ్రహవశాదు దశగ్రహవశాదు దశాంశబలవశాదు సంవత్సరబలవశాదు మాసబలవశాదు పక్షబలవశాదు శత్రువది శత్రుని చానీచ అస్తమిత ఏ గ్రహా అరిష్టస్థానేషు స్థితా
तेषां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्ध्यर्थम् दुःस्वप्न दुःशकुन दुर्निमित्त सूचित भावित आगामि दुष्टारिष्टग्रह दोष पीडा निरहरणापूर्वक संपूर्ण देश सस्य श्यामलता सिद्ध्यर्थम् श्री विद्या मेधार्जित महायज्ञ प्रदोष काल समये षष्टम दिवसे सायंकाल समये ब्राह्मण पंडित सहायेन पूजाक्यं कर्म करिष्ये। आदो निर्विघ्नेन परिसमाप्त्यर्थो परिहाराधनं करिष्ये। करिहे गङ्गावस्ताक्षदेरभ्यर्च करिहे परिहस्तन्निधाय करिहस्समुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले दत्रस्थितो ब्रह्मा मध्ये मातृगुणास्पदाः कुक्षो दुसागरा सर्वे सप्तर्वे भावसुन्दरा ऋग्वेदोऽथर्ववेदः सामवेदो हतर्वणः अङ्गे सहिताः सर्वे गुणानुसमाश्रिताः आरगणे हृदावत् पवित्रे परिरुच्यते उच्चैर्यत्नैर्वर्धते आपो वा इदकं सर्वं विश्वा भूतान्यावः प्राणावाप प्रथमापो नवापो मृतमापः सम्राडापो विराडापः स्वराडापः सन्धारुस्यापो ज्योतिगुस्यापो लघुगुस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वरापो गङ्गे जमुने देव गोदावरि सरस्वते नर्मदे सिन्धु कावेरजलेऽस्मिन् सन्निधिं कुरु कावेरे तुङ्गभद्रानकृष्णवे ज्ञानगौतमे भागेरधेरविख्याता पञ्चगङ्गा प्रगेताः कर्णान्तरकदवर्णा जलः सकलोपचारार्थे गन्धा कदपुटवारतमर्पयामि नमस्करोमि। अपवित्रः पवित्रो वा सर्वावस्थाङ्गदोऽपि वा यस्मदयत्पुण्डरीका कन्दपायाभ्यन्तरश्रीः पूजाद्रव्याणि देवो आत्मानन्दसम्प्रोक्ष अथ पूजनीयदेवता ध्यानो ॐ गणानान्त्वा गणपति गो हवामहे कविं कवे राम भमश्रवस्तमो ये स्वराजं ब्रह्मणां ब्रह्मणस्पदान सुडवन्नो दिविश्रेजसातनो गौरेर्विमाय सलिला निदक्षत्ते कवदे द्विपदे सा चतुष्पदे अष्टावदे नवपदे बभोवदे सहस्राकरा परमे व्योमन्नाद्राबिम्बे गौरी गणाधिपतिं साङ्गं सपरिवारं सारदं धत्रकम् अवाहयामि स्थापयामि पूजयामि असुनीयते पुनरस्मारिरक्ष पुनः प्राणविहनो भोगो ज्योक्पश्यमसौर्यमच्चरन्तमते हृदयान स्वस्ति अमृतं वै प्राणामृतमाव प्राणानेव यथा स्थानमुपह्वयत् स्वामिन् सर्वरगन्नाथ यावत् पूजावधानक तावत् त्वं प्रीति भावेण बिम्बेऽस्मिन् सन्निधिं कुरु स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। गौरे गणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि गौरे गणाधिपतये नमः आवाहयामि आसनार्थे अक्षतान् समर्पयामि गौरे गणाधिपतये नमः नवरत्नखटि सिंहासनं समर्पयामि गौरे गणाधिपतये नमः पादयोः पाद्यं समर्पयामि गौरे गणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि गौरे गणाधिपतये नमः मुखे शुद्ध आचमनीयं समर्पयामि गौरे गणाधिपतये नमः सर्वाङ्गेणस्नानं समर्पयामि ॐ आपोहिष्ठामजभुवस्तान ऊर्जे धातन महेरणक्षते गौरे गणाधिपतये नमः सर्वाङ्गे स्नानं समर्पयामि स्नानानन्तरं शुद्ध आडवनीयं समर्पयामि वस्त्रोपवस्त्रार्थे अक्षतान् समर्पयामि यज्ञोपवेदं परमं पवित्रं ब्रापतेर्यत्सहरं पुरस्ताद् आयुष्यमग्रं मृतिमञ्जरुभ्रं यज्ञोपवेदं बलमस्तु तेरः यज्ञोपवेदार्थम् अक्षतान् समर्पयामि श्रीचन्दनगन्धान्धारयामि गन्धद्वारान्धरादरान् नित्यपुष्टाङ्गरेशने ऐश्वर्यं सर्वभूतानान्तामिहोवः परेश्वर्य ॐ अहिर्वभोगैः परिजयति बाहं जाया हेदिं परिबाधमानः विश्व
कृत्वा वयनान वित्वान पमान पमागों संपर्यपाद विश्वतः या गंगोर यासने भाले या राका या सरस्वते इंद्राणि वः पवोत्रे वर्णानि स्वस्तरे गौरे गणाधिपतये नमः हरिद्राज कुंकुम परिमल द्रव्यार्धमर्पयामि अथ पुष्पैः पूजयामि ओम सुमुखाय नमः ओम एकदंदाय नमः ओम कपिलाय नमः ओम गडकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतवे नमः ओम गणाध्यक्षाय नमः ओम भालतुंड्राय नमः ओम गडाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः महागणाधिपतये नमः नानाविधर्तुकालोद्भवत्र पुष्पाणि समर्पयामि धूपं वनस्पतिरसोद्धूपगन्धाढ्यो गन्धोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि दीपं दर्शयामि धूपदीपान् शुद्धार्थमेवं समर्पयामि नैवेद्यं गृह्कदां देव भक्तिं मे हितरां गुरो ईश्वरं मे वरन्दे हि परत्र जपराङ्गयो गौरी गणाधिपतये नमः ओम बाणाय स्वाहा ओम व्यानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे नमः मध्ये मध्ये पाणियं समर्पयामि उत्तराभोजनं समर्पयामि हस्तवृक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि करोद्वर्तनार्थे चन्दनं समर्पयामि मुखसवासार्थे भोगे फलं समर्पयामि भोगे फलेश्च कर्पूरैर्नागवल्लैर्युक्तो मुक्ताजोरणपाडकृन्नदाम्बूलं प्रतिगृह्यताम् ताम्बूलं समर्पयामि ताम्बूलगर्वनानन्दरुद्ध आरमणीयं समर्पयामि मङ्गलनीराजनम् ॐ मुदाकरात्तमोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलासि लोकरक्षकं अनायक एकनायकं विनाशद वदैत्यकन्नदाजभाजनाजकं नमामितं विनायकं नतेतरातिभीकरं नवोदितार्थभास्वरं न मत्सुरारि निर्जरं न तादिगापदुत्थरं सुरेश्वरं निधेश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रद परात्परं निरन्तरं समस्तलोकशङ्करो निरस्तदैत्य कुञ्जरन्दरेतरो वरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतान् नमस्करोमि भास्वरं अकिञ्चनार्तिमार्दनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रबन्धनाजभेषलं धनञ्जयादिभूषणं कपालदान वारणं भज पुराण वारणं नितान्तकान्ति दन्तकान्ति मन्दकान्तकात्मजो अचिन्त्यरूपमन्दहि मन्दरार्यकृन्दर रदन्तरे निरन्तरं वसन्तमेव योगिनान्तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेडपञ्चरत्नमादरेण ज्वल्वः प्रजल्पति प्रभादगे हृदि स्मरं गणेश्वर अरोगतां दोषतां सदाहितं सपुत्रतां समाहितायुरष्टभूतिमभ्युवैति सोचिरात् जडगणेश जय गणेश रक्षमा
निरादरन्दरयामि शुद्धारमणीयं समर्पयामि रक्षान्धारयामि हस्तं रक्षाल्य मन्त्रपुष्पाञ्जलिः एकदन्दाल विद्महे वक्रदण्डाल धीमहि तन्नो दन्दे प्रचोदयात् कात्यायनाल विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात् गौरेकनाधिपतये नमः वेदोक्तसवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तुलम्बोदराय एकदन्दाल विघ्नविनाशने निवसदाल श्रीवरदमूर्तये नमो नमः चित्रमाश्चादयामि कामराभ्यां भेदयामि ध्यानावाहनादिषोडशोपचार पूजनाख्येन कर्मणा भगवान् सर्वात्मकः सर्वंशी विघ्नेश्वरस्य प्रेणातु विघ्नेश्वरार्पणमस्तु गडानन भगवान् की जय विघ्नेश्वर स्वामी भगवान् की जय।